दक्षो विरिञ्जतनयोदमनोस्तनूजां लब्ध्वा प्रसूतिमिह 16 चापकन्या। धर्मे 13 ददौ पितृषु स्वदां च स्वाहां हविर्भुजि सदें गिरिशे त्वदंशे। दक्षः विरिञ्जतनयः अद मनोः तनूजां लब्ध्वा प्रसूतिम् इह 16 च आपकन्याः चापकन्याः। धर्मे 13 ददौ पितृषु स्वदां च स्वाहां हविर्भुजि सदीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसगं महिदानुभावं यज्जन्मनि प्रमुदिता कृतदूर्यघोषा पुष्पोत्करान् प्रववृषोर्नुनुवू सुरौगा। मूर्तिः हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसगं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुः नुनुवुः सुरौगाः। दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपः समराभिलव्यै पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कणममुं न्यहदां सलीलम्। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सर तप समराभिलव्यै पर्याय निर्मित तप समरौ भवन्तौ शिष्टै एककङ्कणम् अमुं न्यहदां सलीलम्। अन्वाचरन्नुपदिशन्नभिमोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवाल्सि शाक्रोदते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारम्। अन्वाचरन् उपदिशन् अपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रमम् अद्यवाल्सि शक्रः अद ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारम्। कामो वसन्तमलयानिलबन्धुशाली कान्दाकटाक्षविशिखैर्विगसद्विलासै विद्यन्मुहुर्मुहुरगम्बमुदीच्य त्वां बीदस्त्वयाद जगदे मृदुहासभाजा। कामः वसन्तमलयानिलबन्धुशाली कान्दाकटाक्षविशिखैः विगसद्विलासैः विद्यन् मुहुः मुहुः अगम्बम् उदीच्य च त्वां भीतः त्वया अद जगदे मृदुहासभाजा। भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्माननं त्विहजुषध्वमिति ब्रुवाणा त्वं विस्मयेन परिद स्तुवदामदैषां प्रादर्शय स्वपरिचारककादराक्षी। भीत्या अलम् अङ्गज वसन्त सुराङ्गना वः मन्मानसं तु इह जुषध्वम् इति ब्रुवाणः त्वं विस्मयेन परितः स्तुवदाम् अद ऐषां प्रादर्शयः स्वपरिचारक कातराक्षि। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमाभू दत्तां त्वया जगृहुस्त्रभयैव सर्व स्वर्वासि गर्वशमनीं पुनरोर्वशीं ताम्। त्वद्दासिका परिमलैः किल मोहम् आभुः दत्तां त्वया जगृहुः त्रभया एव सर्व स्वर्वासि गर्वशमनीं पुनः उर्वशीं ताम्। दृष्ट्वोर्वशीं तव कदां च निशम्य शक्र पर्याकुलो जनिभवन् महिमावमर्षाद् एवं प्रशान्त रमणीयतरावताराद् त्वत्तो दिगो वरद कृष्णतनुस्त्वमेव। दृष्ट्वा उर्वशीं तव कदां च निशम्य शक्रः पर्याकुलः अजनि भवन् महिम अवमर्षाद् भवन् महिमावमर्षाद् भवन् महिम अवमर्षाद् एवं प्रशान्त रमणीय तर अवताराद् त्वत्तः अधिकः वरद कृष्ण तनुः त्वम् एव। दक्षस्तु धातुरधिलाळनया रजोऽन्धो नात्यादृदस्त्वयि च कष्टमशान्तिरासीद् येन व्यरुन्द भवत्तनुमेव सर्वं यज्ञे च वैरपि शुने स्वसुधां व्यमानीद्। दक्षः तु धातुः अधिलाळनया रजः अन्तः न अत्यादृतः त्वयि च कष्टम् अशान्तिः आसीत् येन व्यरुन्द सः भवत्तनुम् एव सर्वं यज्ञे च वैरपिशुने स्वसुधां व्यमानीत्। क्रुद्धेशमर्दितमघ सदुकृतशीर्षो देवप्रसादिदहरादलब्धजीवा त्वत्पूरितक्रतुवर पुनरापशान्तिं सत्त्वं प्रशान्तिकर पाहि मरुत्पुरेशा। क्रुद्धेश मर्दितमघः सदु कृतशीर्षः देवप्रसादितहराद् अद लब्धजीवः त्वद् पूरित क्रतुवरः पुनः आपशान्तिं सः त्वं प्रशान्तिकर पाहि मरुत्पुरेश।